यो वैतां ब्रह्मणो वेद अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः आयुर्दा अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुकव्यं पितेव पुत्रमभिरक्षतादिमम् पश्यति पुत्रं पश्यति पौत्रम् प्रप्रजया पशुभिर्मिथुनैर्जायते यस्यैवं विदुषोऽग्निहोत्रं जुह्वति य उचैन देवं वेद संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तम् श्रेयोवशेय आयः सम्भूतं भूतम् चित्रः केतुः प्रभानाभां सम्भान् ज्योतिष्मागस्तेजस्मानातपग्रस्तपन्नभितपन्नो रोचनो रोचमानः शोभनः शोभमानः कल्याणः वर्धयेनमेनं वर्धय वर्धयैनं महते महत एनं वर्धय वर्धयैनं महते एनं महते महत एनमेनं महते सौभगाय सौभगाय महत एनमेनं महते सौभगाय महते सौभगाय सौभगाय महते महते सौभगाय विश्वे विश्वे सौभगाय महते महते सौभगाय विश्वे सौभगाय विश्वे विश्वे सौभगाय सौभगाय विश्व एनमेनं विश्वे सौभगाय सौभगाय विश्व एनं विश्व एनमेनं विश्वे विश्व एनमन्वन्वेनं विश्वे विश्व एनमनु एनमन्वन्वेनमेनमनुमदन्तु मदन्त्वन्वेनमेनमनुमदन्तु अनुमदन्तु मदन्त्वन्मनुमदन्तु देवा देवा मदन्त्वन्मनुमदन्तु देवाः मदन्तु देवा देवा मदन्तु मदन्तु देवाः देवा इति देवाः श्रियमेवावरुन्धे शीते वाते पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे सुन्दराय शुभाङ्गाय मङ्गलाय महौजसे सिंहशैलनिवासाय श्रीनृसिंहाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति।